येनाक्षरसमां नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ पाणिनीयसूत्रपाठे पञ्चमाध्याये प्रथमः पादः। Those who would like to chant, kindly raise hand. First we will have some practice session. ये वक्तुमिच्छन्ति हस्तम् उन्नयन्तु. Am I audible now? संदाला पद्मावती भगिनी. प्रारम्भम्। अथ पाणिनीयसूत्रपाठे पञ्चमाध्याये प्रथमः पादः। प्राक्रीताच्छः उगवादिभ्यो यत् सम्बलाच्च संज्ञायां विभाषा हविरपूपादिभ्यः यत् खलयवमाशतिलवृषब्रह्मणश्च अजाविभ्याम् आत्मविश्वजनभोगोत्तरपदात् खः सर्वपुरुषाभ्याम् नडन्यो मानवचरकाभ्यां खै तदर्थं विकृते प्रकृतौ चदिरूपदि बले दै वृषभोपानहोर्न्यः चर्मणो तदस्य तस्मिन् स्यादिति परिखायाढै प्राग्वतेष्ठै आर्हादगोपुच्छ संख्या परिमाणा असमासे निष्कादिभ्यः शताच्चाटन्यतावशते संख्याया अतिशदन्तायाः कन्न वतोरिड्वा विंशतित्रिंशद्भ्यां गुन्न संज्ञायाम्। धन्यवादः। हेमा भगिनी, हेमा यलवर्ति। वतोरिड्वा विंशतित्रिंशद्भ्यां डुवण् संज्ञायां कंसाट्टिटन् स्तूर्पादनन्यतरस्यां सहस्रवसनादन् अद्यार्धपूर्वाद् संज्ञायाम् अद्यर्धपूर्वाद्विगोर्लुग संज्ञायाम् पूर्वा इति नास्ति, पूर्वद्विगोर् अद्यर्धपूर्वदिगोर्लुग संज्ञायां विभाषा कार्षपण सहस्राभ्यां द्वित्रिपूर्वात् पूर्वान्निष्कात् बिस्ताच्च विंशातिकात् कः कार्यायीखन् पणपाद शांति राजा गोपाल। नमस्ते महोदय। हाँ नमस्ते। पनपादमाशशताद्यत् शानाद्वा द्वित्रिपूर्वादञ्च तेन क्रीतं तस्य निमित्तं संयोगोत्पातौ गोद्व्यचो संख्या परिमाणाश्वादेर्यत्
पुत्रा च सर्वभूमिपृथिवीभ्यां नञौ तस्येश्वरः तत्र विदित इति च लोक सर्वलोकाढ्यै तस्य वापः पात्राष्टन् तदस्मिन् वृद्ध्याय लाभशुल्कोपदादीयते अलं भगिनि पूर्ण अलं धन्यवादः ओके कुत्रतः? अनुराधा भगिनि कुत्रतः? कुतः एतत् 48 पूर्णार्धाढ्यं पूरणार्धाट्ठन् भागाध्यच्च तद्धरति वहत्या वहति भाराद्वंशादिभ्यः वस्नद्रव्याभ्यां ठन् कनौ सम्भवत्यवहरति पचति आडकाचितपात्रात् होन्यतरस्यां द्विगोहोष्ठश्च कुञ्चालुक्तौ च वस्नभृतयः तदस्य परिमाणं संख्यायाः संज्ञा संगसूत्राध्ययनेषु 14 नमस्कार नमस्कारः स्त्री होर्न्यः चर्मणोन् तदस्य तस्मिन् स्यादिति परिकायाठन् प्राग्वदेष्टन् आर्घादगोपुच्च संख्या आर्घादगोपुच्च संख्या परिमाणाठक् असमासे निष्कादिभ्यः शताश्च टन्यतावशते संख्याया अतिशदन्तायाः कन् वतोरिड्वा विंशतित्रिंशद्भ्यां गुणसंख्यायाम् अलं भगिनि धन्यवादः अलं त्रिपुरसुन्दरी भगिनि महोदय विंशतित्रिंशद्भ्याजुवन्नुसंज्ञाया कंसाटिठन् शूर्पाधन्यन्यतरस्यां शतमानविंशतिकसहस्रवसनाधन्य अध्यार्धपूर्वद्विगोर्लुक् संज्ञायां विभाषाकाशपनसहस्राभ्यां द्वित्रिपूर्वानिष्कात् विस्ताच्च विंशतिकात्खः कार्याईकन् पनपादमाश शताद्यत् शनाद्वा द्वित्रिपूर्वाधञ्च तेन क्रीतं तस्य निमित्तं संयोगोत्पातौ गोध्योच्च संख्या गोद्यछो संज्ञा परिमाणश्चार्देर्यत् पुत्रा च सर्वभूमि अलं भगिनि अलं हरि ओम् थैंक यू सुजाता भगिनी नमस्ते महोदय नमस्ते सर्वभूमिपृथिवीभ्यामणयौ तस्येश्वरः तत्र विदित इति च लोकसर्वलोकाढ्यै तस्य वापः पात्राष्ठन् तदस्मिन् वृद्ध्याय लाभशुल्कोपदादीयते पूरणार्धाढ्यन् भागाद्यच्च तद्धरति वहत्या वहति भाराद्वंशादिभ्यः वस्नद्रव्याभ्यां टन् खनौ स्क्रीन्
सम्भवत्यवहरति पचति आढकाचितपात्रात् कोऽन्यतरस्यां द्विगोष्ठञ्च कुलिजाल्लुक्खौ च सोऽस्यांशवस्नभृतयः तदस्य परिमाणं संख्यायाः संज्ञासङ्घसूत्राध्ययनेषु पङ्क्तिविंशति त्रिंशत् चत्वारिंशत् पञ्चाशत् षष्टि सप्तत्यशीति नवतिशतं पञ्चदृशतौ वर्गे वा अलं भगिनि अलमलं धन्यवादः तत्र पञ्चदशतौ वर्गे वा you have to tell two dakaras. ओके पञ्चदशतौ वर्गे वा इदानीं सम्यक् उक्तं पञ्चदशतौ तावत् अस्तु Sujata Bhagini अभूत् किल if you have already chanted kindly lower your hand Subbaram Mahoday नमस्कारः महोदय नमस्ते पञ्चदशतौ वर्गे वा सप्तनोः छन्दसि त्रिंशच्चत्वारिंशतोर्ब्राह्मणे संज्ञायां डन् तद् अर्हति चेदादिभ्यो नित्यं शीर्षाच्चेदाद्यच्च दण्डादिभ्यः छन्दसि च पात्राद्दंश्च कडङ्कर दक्षिणाच्च च स्थालीबिलात् स्क्रीन् स्थालीबिलात् यज्ञर्त्विद्यां घकयौ आरायण तुरायण चान्द्रायणं वर्तयति संशयमापन्नः योजनं गच्छति पतष्टं पन्तोन नित्यम् उत्तरपतेनाहृतं च कालात् तेन निर्वृत्तं तमदीष्टो भूतो भावी मासाद्वयस्य यत्कखयौ धन्यवादः नमस्कारः चित्रा भगिनी Geeta Krishnamurthy Bhagini, did you tell? No, never, Mahoday. For the past 1 week, I've kept my hand raising and it's just like that only. Today you will get a chance. Definitely you will get a chance. I hope so. Thank you, Mahoday. Okay, Chitra Bhagini. नमस्ते Namaste. प्राक्रीताचः उगवादिभ्यो यत् कम्बलाच्च संज्ञाया विभाषा कविरपूपादिभ्यः तस्मै हितं शरीरावयवाद्यत् खलयवमाशतिलवृषब्रह्मणश्च अजाविभ्यान्त्यन् Can you repeat Khalayava? खलयवमाशतिलवृषब्रह्मणश्च अजाविभ्यान्त्यन् आत्मन् विश्वजनभोगोत्तरपदार्थः सर्वपुरुषाभ्यान्नढयो मानवचरकाभ्याङ्खन् तदर्थं विकृतेः प्रकृतौ चदिरुपदि बलेर्ढन् वृषभोपानहोर्ण्यः चर्मणोऽन्य तदस्य तदस्मिन् स्यादिति परिखायाढन् प्राग्वतेष्ठन् आर्हादगोपुच्च संख्या परिमाणार्थक असमासे निष्कादिभ्यः शताच्छठन्यतावशते संख्याया अतिशदन्ताया गीता कृष्णमूर्ति शताच्छठन् धन्यवादः महोदय श्रीगुरुभ्यो नमः कुतः महोदय कुतः एकविंशति शताच्छठन् शताच्छठन् यतावशते संख्याया अतिशतान्ताया कन् वतोरिड्वा विंशति त्रिंशद्भयां
No. Correct? Trimshadbhyam Bhunna Sanyayam Kamsathitan Shurpadainyatarasyam Shurpadainyatarasyam. Do I split it, Mahoday, there? Shurpadananyatarasyam. Shurpadananyatarasyam Shatamana Vimshatika Sahasra Vasanadana. Correct? Shatamana Vimshatika Correct. Sahasra Vasanat. Okay. Adyardha Purva Dvigorluga Sanyayam Vibhasha Karshapana Sahasrabhyam Tvitripurvanishkat Bistacha किञ्चित् उपरि करोतु महोदय कृपया. बिस्ताच विंशतिकात् खः Draken. How do you say that, Mahoday? 33. Arya Egan. Kharya Ekan Panapadamaşattadhyat Shanadva Dvitripurvadancha Tena Kritam Tasya Nimittam Sanyogat Patau Godvya Cho Sankhya Parimanashvaderyat Putracha cha Sarvabhumi Prithivibhya Mananyau Tasyaishwarah. किंचित् उपरि महोदय कृपया. Alam भगिनी. धन्यवादः. लक्ष्मी भगिनी. महोदय राम राम. तस्येश्वरः तत्र विदित इति च लोक सर्वलोकार्थै तस्य बापः पात्रात् ष्टन् तदस्मिन् वृद्ध्याय शुल्कोपदादीयते पूरणार्धार्थन् भागात्यच्च तद्धरति वहति भाराध्वंसादिभ्यः वस्नद्रव्याभ्यां टङ्कनौ सम्भवत्य वहरति पचति आडकाचितपात्रात्कोऽन्यतरस्यां विघोष्टंश्च कुलिजाल्लुक्खौ च सोऽस्यांशवस्नभृतयः तदस्य परिमाणं संख्यायाः संख्यासङ्गसूत्राध्ययनेषु पंक्ति 20 30 40 50 60 70 90 पंचदशतो वर्गे वा सप्तनो छन्दसि. धन्यवादः. वेंकटरामन महोदय. यस वेंकटरामन. नमस्ते. सप्तनों छन्दसि त्रिंशत्त्वारिंशतो ब्राह्मणे संज्ञायां दन् तदर्हति छेदोभ्यो नित्यं शीर्षच्छेदाद्यच्च दण्डादिभ्यो यः छन्दसि च पात्रादंशच्च खडङ्गर दक्षिणाच्च च स्थालिबिलात् यज्ञव्यां दखण्डौ पारायण तुरायण सान्द्रायणं वर्तयति संशयमापन्नः योजनं गच्छति पतः स्कन् पन्तो न नित्यम् उत्तरपतेनाकृतं च कालात् तेन निवृत्तं कमधिष्ठो भृतो भूतो भावी मासाद्वयसि यत्कन्यौ
द्विगो तावदेव। धन्यवादः। Namaste, Mahoday. नमस्ते। I would like to chant. You can chant Bharaneshwar. From first onwards. Yes. प्राक्रीतातः उगवादिभ्यो यत् कम्बलाच्च संज्ञायां विभाषा हविरपूपादिभ्यः तस्मै हितं शरीरावयवात् यत् कालयवमाशतिलवृषब्रह्मणश्च अजाविभ्यां त्यन् आत्मन् विश्वजन भोगोत्तरपादात्खः पदात्खः सर्वपुरुषाभ्यां नैनौ नढनौ सर्वपुरुषाभ्यां नढनौ मानवचरकाभ्यां खै तदर्थं विकृतेः प्रकृतौ। धन्यवादः। अथ पाणिनीयसूत्रपाठे पंचमाध्याये प्रथमः पादः। अथ पाणिनीयसूत्रपाठे पंचमाध्याये प्रथमः पादः। अथ पाणिनीयसूत्रपाठे पंचमाध्याये प्रथमः पादः। प्राक्रीताच्छः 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 उगवादिभ्यो यत् उगवादिभ्यो यत् उगवादिभ्यो यत् कम्बलाच्च संज्ञायां कम्बलाच्च संज्ञायां विभाषा हविरपूपादिभ्यः तस्मै हितं शरीरावयवाद्यत् खलयवमाशतिलवृषब्रह्मणश्च अजाविभ्यान्थ्यन् आत्मन् विश्वजन भोगोत्तरपदात्खः सर्वपुरुषाभ्यां नढयौ मानवचरकाभ्याङ्खै तदर्थं विकृतेः प्रकृतौ छदिरुपधिबलेढै वृषभोपानहोर्ण्यः चर्मणोञ् तदस्य तदस्मिन्निति स्यादिति परिखायाढै प्राग्वतेष्ठै आर्हादगोपुच्छ संख्या परिमाणार्थक असमासे निष्कादिभ्यः तताच्च धन्यता वशते
शताच्चठन्यतावशते शताच्चठन्यतावशते संख्याया अतिशदन्तायाः कन् संख्याया अतिशदन्तायाः कन् संख्याया अतिशदन्तायाः कन् वतोरिड्वा वतोरिड्वा विंशतित्रिंशद्भ्यां डुन्न संज्ञायां विंशतित्रिंशद्भ्यां डुन्न संज्ञायां कंसाट्टिठन् शूर्पादयन्यतरस्यां शतमानविंशतिकसहस्रवसनादन् अध्यर्थपूर्वद्विगोर्लुगसंज्ञायां विभाषाकार्षापणसहस्राभ्यां द्वित्रिपूर्वान्निष्कात् बिस्ताच्च विंशतिकात्खः कार्याईकन् पणपादमाशशताद्यत् शाणाद्वा द्वित्रिपूर्वादञ्च तेन क्रीतं तस्य निमित्तं संयोगोत्पातौ गोद्व्यचो संख्यापरिमाणाश्वादेर्यत् पुत्राच्छ च सर्वभूमिपृथिवीभ्यामणयौ धन्यवादाः स्नेहा भगिनी राम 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 सर्वभूमिपृथिवीभ्यामणयौ तस्येश्वरः तत्र विदित इति च लोकसर्वलोकाठैं तस्य वापः पात्राष्ठन् तदस्मिन् वृद्ध्याय लाभशुल्कोपदादीयते पूरणार्धाठन् भागाद्यच्च तद्धरति वहत्यावहति भाराद्वंशादिभ्यः वस्नद्रव्याभ्याण्ठन् कनौ संभवत्यवहरति पचति आढकाचितपात्रात् खोन्यतरस्याम्
द्विगोष्ठंश्च द्विगोष्ठंश्च कुलिजाल्लुक्कखौ च कुलिजाल्लुक्कखौ च मया सम्यक् न उक्तं कुलिजाल्लुक्खौ च कुलिजाल्लुक्खौ च सोऽस्यांशवस्नभृतयः सोऽस्यांशवस्नभृतयः तदस्य परिमाणं संख्यायाः संज्ञा संघसूत्राध्ययनेषु पंक्तिविंशति त्रिंशत् चत्वारिंशत् पञ्चाशत् षष्टि सप्तत्यशीति नवतिशतम् पञ्चदशतौ वर्गे वा सप्तनोइ छन्दसि त्रिंशच्चत्वारिंशतोर्ब्राह्मणे संज्ञायाण्डन् त्रिंशच्चत्वारिंशतोर्ब्राह्मणे संज्ञायां तदर्हति छेदादिभ्यो नित्यं शीर्षच्छेदाद्यच्च दण्डादिभ्यः छन्दसि च पात्राद्घंश्च कडङ्करदक्षिणाच्छ च स्थालीबिलात् यज्ञर्त्विग्भ्यां घकञौ एकनिमिषं यज्ञ ऋत्विग्भ्यां ऋत्विग् इत्युक्ते यः यज्ञं करोति सः ऋत्विग् सो यज्ञर्त्विग्भ्यां that guy is not heard यज्ञर्त्विग्भ्यां घकञौ पारायणतुरायण चान्द्रायणं वर्तयति संशयमापन्नः योजनं गच्छति पथश्कन् पन्थोणनित्यम् उत्तरपथेनाहृतं च कालात् तेन निर्वृत्तं तमधीष्टो भृतो भूतो भावी मासाद्वयसि यत्खञौ येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृष्णं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः वेरी गुड एकनिमिषम्
I will call out the names. A.K. Satyamurthy. अस्ति वा? नमस्ते महोदय. नमस्ते महोदय. नमस्ते. अदारी ज्योत्स्ना. Aditya 07. Anasuya. अस्मि महोदय. Anuradha Singhi. I just want to see your face and then hear your voice. Anuraga Jha. Not there. Archana Sherekar. Not there. Arpit. Not there. B. Arun Kumar Tangaven. I think he's there. Oh, there? Not there. B. Lavanya. Balasubramanyam P. Bharanishwari K.A. Yes, sir. That means. Bhagyalakshmi M. I think she's also there. Bharati Ji. Bhavini Kimani. Binay. Biplab Chakravarti. Vishwajit De. Vishwajit Mahodaya, I think he's there, right? Not, he's not there. Chitra Shrikant. Namaste Mahodaya. Asmi. Very good. Devavrata Parthasarathi. Dr. Soumya Prashant. Hari Om. Namaste Bhagini. Durga Gopala Krishna. Ekta Pathak. Anne Marie. Anne Marie is there? No. Faizan Khan. Geeta Krishnamurthy. Asmi Mahodaya. Namaskaraha. Gilles Mahodaya. Gyan Singh. Harilakshmi BT. Harsha Verma. Hemalata Rao. Hemalata Rao. Hemavati Shankar. Hiranmayi. Indu Vivek. Iluya Ustimenko. It's a Russian name, I think. Jawahar Chaudhary. Jawahar Kannan. Jawahar Kannan Mahodaya. Namaste Mahodaya. Namaste Mahodaya. GK Kire. Jia Prakash. Hiranmayi P. Krishna Mandal. Krishna Bhagini. She's not there. Lakshmi Rajyam Addepalli. Lakshmi Ram Subramanyam. Lakshya Tyagi. Lalita Namaste Narasimhan. Mahodaya. Very good. Lalita Narasimhan. Lanka Suryakantam. Very good. ML Gupta. Manas De. Manasvi Sharma. Mandeep Singh. Maruti. Muttulakshmi Srinivasan. Ram Ram Mahodaya. Ram Ram. Nalini Sampath. अस्मि महोदय. Nalini Srinivasan. Narasimhan. Nayana. Nitya Sharma. Oscar Jonathan. Parthasarathi Swadani. Adiyandas. Pooja Unni. Namaskaram, sir. Pungudi Hariharan. She's there, I think. Purni Ji. Pradeep Putlur. Pradyumna. Pragati Hegade. अस्मि महोदय. Uttamam. Pratibha Ramesh Kale. Pratyavijna Anuttara. Pravash Mishra. Pushpalata Sridhar. Pushparaj Singh. R. Tripura Sundari. Bhagini. अस्मि महोदय. Radjane Sheshatri. Raghavendra Mahodaya. Raghu. Rajashri Binde. Rajendra Gavale. Raki Haldar. Ralamelu. Ramakrishna Shastri Mahodaya. Ramakrishna Shastri, he is usually regular. Ramakrishna Iyer. Rashi. Ravi. Rekha. Rev Yushi. Yes, Jayanti. Yes, Venkatraman. Mahodaya. Subhasayam Mahodaya. Yes, Akhila Bhagini. I think she's Namaste there. Mahodaya. Sagar Hegade. Namaste sir. Sagar Mishra. Shakti. Yes, Samiksha Puranik.
सम्पूर्णं सांदला पद्मावती राम राम महोदय। शंकरी राम राम शंकरी रमेश सपना अरुंधति शारदा गोपालन शारदा पल्वल्सा शारदा गोपालन I think is there. सरजा शांति राजगोपालन नमस्ते महोदय। राम राम शारदा देवी शिखा शर्मा राम राम सर। शारदा शिखा शर्मा राम शारदा देवी राम राम श्लोक उपाध्याय श्रवणी श्यामला राजीव श्याम सुब्रमण्यम नमस्ते महोदय। राम राम शैला वेंकटरामन सिद्धि कुलकर्णी हरि ओम हाँ सिद्धि वा शैलजा शैलजा ओके हाँ अदा वेंकटरामन पेर्ला इरुक्किल्ला अदनाला ओके ओके हाँ शिवकुमार अय्यदुरै शिवरंजनी कृष्णमणि SN is there. Sneha Burla Sneha is there. Sonia Bhagini नमस्ते। Soumya CS Soumya R Shrikriti Narayana Srividya R Srinivasa Rao Srinivasan Sampat Kumaran I think he's there. Srinivasan BN Sriranjani Mohan Raman Srividya Balakrishna हरि ओम सर। Ram Ram Srividya Ram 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 Subbalakshmi Subbarao Bhamidi श्री रंजनी हरि ओम हरि ओम सर। Hari Om हरि ओम सर सब्बाराव भवड़ी। right Hari Om Suchitra J Sujata नमस्ते महोदय। Suchitra J okay Ram Ram Sujata Sunil Shanta Sunita Hegade Sushila Subramanyam Namaskaram नमस्कार। Swaminatha Sitarama Sharma Srishti Swami Karuna Swasti Devarshi Tejas Thia Uma Avadhani Uma Maheshwara Rao V Kasturi Harini Vanaja Vani Kadur उमा अवधानी राम राम। Uma Avadhani Ram Ram okay Venkatraman Shiva Subramanian Ven M Ram Ram Buddha sir, I am Ram Hashmi. Ram Ven M Buddhananda. There are totally 3 Venkatramans actually. One more Venkatraman is there. Vihan Puranik. Yes, Venkatraman. Venkatraman Shiva Subramani. Shiva Subramani. Okay. Then we have Vihan Puranik, Vimala, Vinay Vivek, Vishwanathan Iyer, Yalavarti Hema Chaudhary. नमस्ते राम राम महोदय। विश्वनाथन अय्यर राम राम। Vishwanathan Iyer. राम Yalavarti Hema Chaudhary. राम नमस्ते महोदय। Yamuna. Okay, very good. धन्यवादाः। अहमपि अस्मि अनुराधा। प्रथम भागे एव भवतां नाम आहूतवान्। पञ्चम नाम भवतयाः एव अस्ति अनुराधा सिंह स्थापितवान्। धन्यवादः। नमस्कारं महोदय। I am Ramakrishna Shastra. I forgot to on speaker microphone. Okay. That's why I know you are there, so I have marked it. Namaskaram. Thank you. धन्यवादः महोदय। धन्यवादः. Yeah, I should also become familiar with you all. So after having learnt 8 chapters, if I don't know your name also, what kind of a teacher I am? So that is the exercise. Nowhere to this one to police you or monitor you. I am not doing this. I am doing this just as Nama Sankirtanam. Every day I do the Nama Sankirtanam of all of this in 10 minutes before 6 o'clock. So I will remember all your names at least by the end of the course. धन्यवादः महोदय। राम राम। धन्यवादः महोदय। धन्यवादः महोदय। धन्यवादः महोदय। राम राम। धन्यवादः राम राम महोदय।